हरिः ओम् श्रीगुरुभ्यो नमः। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अथ प्रथमं दशकम् भगवन्महिमानुवर्णनम्। सान्द्रानन्दावबोधात्मकमनुभमिदं कालदेशावदिभ्यां निर्मुक्तं नित्यमुक्तं निगमसदसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुभवनपुरे हन्तभाग्यं जनानाम्। एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्भावाचादिया वा भजति भजति शूद्रदैव स्फुटेयम्। एते धावत् स्वयं स्थिरधरमनसा विश्वपीडाभहत्यै निःशेषात्मानमेनं पुरभवनपुराधीशमेवाश्रयामः। सत्त्वय्यत्तत्पराभ्याम परिकलनधो निर्मलं तेन धावत् भूतैर्भूतेन्द्रियैस्ते प्रवृद्धि बहुशः श्रूयते व्यासवाक्यम्। तत्त्वच्चद्भात्यदच्चादिदपरसुख चिद्गर्भनिर्भासरूपं तस्मिन् धन्यारमन्दे श्रुतिमदिमधुरे सुग्रहे विग्रहे ते निष्कम्भे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्तावलि सुभगदमे निर्मल ब्रह्मसिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन् निर्भयाभारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसदि कल्पापि कल्पादिकाले तस्या संशुद्धमतमश्रं कमपि तमधिरो धायकं सत्त्वरूपं सत्त्वं धृत्वा ददासि स्वमहिम विभवा कुण्डवैकुण्ठरूपं तत्ते प्रत्यग्रधारा धरललितकला यावली केलिकारं लावण्यस्य कस्सारं सुहृदि जनसृषां पूर्णपुण्यावतारं लक्ष्मी निःशङ्गलीला निलयनममृतस्यन्द सन्तोषमन्तः सिञ्जः संसिन्दकानां पबरनुकलये मारुदागारनाथ कष्टाते सृष्टिचेष्टा बहुतर भवगे तावका जीवभाजाम् इत्येवं पूर्वमालो चितमचितमया नैव मध्याभिजाने नो चेत् जीवाहतं वा मधुरधरमिदं त्वद्वपुश्चित्रसाद्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम्बोधि भूरेरमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थान्यव्यकामानजस्रं विदरति परमानन्दसान्द्राङ्गदिं च निःशेषलभ्यो निरवधिकबलः पारिजातो हरे त्वं क्षुद्रं तं चक्रवाडी हृदमभिलषति व्यर्थमर्तिव्रजोऽयं कारुण्यात् काममन्यं तदति खलु परे स्वात्मदस्त्वं विशेषात् ऐश्वर्यादीश तेन्ये जगति परजने
स्वात्मनोऽपीश्वरस्त्वम् तैयुच्चैरारमन्दिः प्रतिपद मधुरे चेनदास्पीदभाग्याः त्वञ्चात्मा रामये वेत् यदलकुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजः संहारि वीर्यं विमलमभियशो निःस्पृहैर्चोपगीतम् अङ्गाशङ्गा सदाश्री अखिल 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 विदश्रीन क्वापि ते सङ्गवार्ता तत्त्वादाकारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि इति श्रीमन्नारायणीये भगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वितीयं दशकम् श्रीभगवद्रूपवर्णनम् सूर्यस्पर्धिकिरीटमूर्ततिलक प्रोद्भासि बालान्तरम् कारुण्याकुलनेत्रमार्तहसितोल्लासं सुनासापुटम् कण्डोद्यन्मकराभकुण्डलयुगम् कण्डोज्ज्वलकौस्तुभम् त्वद्रूपं वनमाल्यहारपडल श्रीवत्सदीतं भजेः केयूराङ्गदकङ्गणोत्तममहा रत्नाङ्गुलीयाङ्गितश्रीमद्बाकुसदुष्कसङ्गदगदा शृङ्गारि पङ्गेरुकाम् काञ्चित् काञ्चन काञ्जिलाञ्जितलसत् पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्चित्तिदम् यत्रैलोक्यमहीयसोऽभिमहितं सम्मोहनं मोहनात् कान्तिनिधानतोऽपि माधुर्यदुर्यादपि सौन्दर्योस्तरतोऽपि सुन्दरतरं त्वत्रूपमाश्चर्यतो आश्चर्यं भुवनेन कस्य कुतुकम् उष्णादि विष्णो विभो तत्तादृङ् मधुरात्मकं तव बभु सम्प्राप्य सम्पन्मयी सा देवी परमो सुखा चिरतरन् नास्ते स्वभक्तेष्वपि तेनास्याबद कष्टमच्युत विभो त्वत्रूपमानोज्ञ प्रेमस्थैर्यमयाद चापलफलात् चापल्यवार्तोदभूत् लक्ष्मीस्तावकरामणीयक हृदय वेयं परेष्वस्तिरे नन्यदभिप्रमाणमधुना वक्ष्यामि लक्ष्मीपदे ये त्वध्यानगुणानुकीर्तनरसा सक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितः प्रस्तावदत्तादरा एवं भूतमनोज्ञता नवसुधा निश्यन्दसन्दोहनम् त्वत्रूपं परचिद्रसायनमयं चेदोहरं शृण्वताम् सत्यप्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गम् व्यासिञ्चत्यभिषीदबाष्पविसरैः आनन्दमूर्च्छोद्भवैः एवं भूतदया हि भक्त्यभिहितो योगस्स योगत्वयात् कर्मज्ञानमयात् पुरुषोत्तमतरो योगीश्वरर्घीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैः लभ्या रमावल्लभ निष्कामण्यतस्वधर्मचरं यत्कर्म योगाभिदं तद्धूरेद्य फलं यथौपनिषद ज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्मात् विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वाधीयसि श्रेयसि अत्यायासकराणि कर्मपटलान् आश्चर्यनिर्यन्मलाः
बोधे भक्तिपदे पथे तवाप्युचितताम् आयान्ति किं तावता दृष्ट्वा तर्कपदे परं तव वपुः ब्रह्माख्यमन्ये पुनः सिद्धार्थत्व प्रदे विचिन्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु रसामृतजरी निर्मग्नेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवी अक्लेशतस्तन्वदी सत्यसिद्धिकरी जयत्यै विभो सैवास्तु मे त्वत्पदप्रेम प्रौढिरसार्धर रसार्धता धृततरं पातालयाधीश्वर इति श्रीभगवद्रूपवर्णनम् द्वितीयं दशकं समाप्तम् नारायणाखिल कुरो भगवन्नमस्ते नारायणाखिल कुरो भगवन्नमस्ते अथ तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थना च पठन्तो नामानि प्रथमपरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरदकथयन्तो गुणकथाः चरन्तो ये भक्ता त्वयि खलु रमन्ते परममुम् अकन्तन्यान्मन्ये समधिगत सर्वाभिलक्षितान् कदक्लिष्टं कष्टं तव चरणसेवा रसभरेभ्य नासक्तं चित्तं भवति पदविष्णो गुरुतयां भवत्पादाम्बोज स्मरणरसिको नाम निवहान् अकङ्कायं गायं उकचन विवत्स्यामि विजने कृपाते जादा चेत् किमिव न हि लभ्यं तनुभृताम् मदीयक्लेशौक प्रशमनदशा नाम गीयति न के लोकेऽस्मिन् निशमयि शोघाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु कूडात्मकदयः भवत्पादाम्भोज स्मरणविरुजो नारदमुखाः चरन्दीशस्वैरं सततपरिनिर्बाधपरचित् सदानन्दात्वैत प्रसरपरिमग्ना किमपरम् भवद्भक्तिस्पीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौकन् अकलहृदि सन्देहकणिका न चेद्भ्या सस्योक्तिस्तव च वचनं नैकमवचः भवेन्मिथ्यारत्या पुरुषवच प्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिल परिताप प्रशमनी पुनश्चान्दे स्वान्ते विमल परिबोधोदयमिलन् महानन्दात्वैतं तिषति किमद प्रात्यमपरं विधूय क्लेशान् मे गुरुचरणयुग्मन् हृदरसं भवेत् क्षेत्रप्राप्तौ करमभिचते पूजनविधौ भवन्मूर्त्यालोके नयनमतते पादतुलसी परिग्राणे ग्राणं श्रवणमभिते चारुचरिते प्रबुधा दिव्यादि प्रसभचलिते मामगः हृदि त्वदीयन्तद्रूपम् परमसुखसिद्रूपमुदीयात् उदञ्जत्रोमाञ्चो कलितबहुहर्षाश्रु निवहः यथा विस्मर्यासं दुर्भशमपीडा परिभवान् मरुत्केहादीश त्वयि खलु पराञ्चोऽपि सुखिनः भव स्नेही सोऽहं स्वबहु परितप्ते च किमिदम् अकीर्तिस्ते मा भूत् वरदगदभारं प्रशमयन्
भवद्भक्तोऽतंसं जडिति गुरुमां कंसतमन तमन किमुक्तैर्भूयोऽपि स्तव हि करुणा यावदुदीयाद्हन् तावद्देव प्रहित विविधार्थ प्रलभितः पुरः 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 क्लिर्वृत्ते पादे वरद तव नेष्यामि दिवसान् यदा शक्तिव्यक्तं नदि निषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थना चेति तृतीयं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च। कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनैयया स्पष्टमष्टविधयोगचर्यया पुष्टया तव तुष्टिमाप्नुयाम् ब्रह्मचर्य दृढतादिपर्यमै आप्लवादिनियमैष भाविताः कुर्महे दृढममी सुखासनं पङ्कजात्यमभिवा भवत्पराः तारमन्दरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयाददाबहृद् यास्महे भवदुपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतः धारयेम धिषणा मुहुर्मुहुः तेन भक्तिरसमन्तरात्रदा मुत्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशा आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीसृषीम् उन्मिषन्मधुरधा हृदात्मनां चान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि देव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिता पुनरधः परिच्युधौ आरभेमहि च धारणादिकम् इत्थमभ्यसन निर्भलोल्लस त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गधाः सञ्चरेम शुगनारथादिवत् त्वत्समाधिविजये पुनः मंशुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यजशुषुं नयाशनैः लिङ्गदेहमभिचन्त्य जन्नतो दीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुदुकीदमूर्ततः सार्धमेव करणैर्निरीयते अग्निवासरबलक्षपक्षकैः उत्तरायण जुषा च दैवदैः प्रापितोरविपदं भवत्परः मोदवान् ध्रुवपदान्दमीयते आस्थितो तमकरालये यदा शेषवक्त्रदहनोष्मणार्त्यते ईयते भवदुपाश्रयस्तदा वेदसत्पदमदः पुरैव वा तत्र वा तव पदे तवावसन् प्राकृतः प्रलययेदि मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते सविभृत्य जगदण्डमोजसा तस्य तस्य चक्षिति भयो महोनिल यो महत् प्रकृति सप्तकावृतिः तत्तदात्मकतया विशन् सुखी यादिते पदमनावृत विभो अर्चिरादिकदिमीतृषीं व्रजन् विच्युदिन्न भजते जगत्पते सच्चिदात्मक भवत् पुनोदयान् उच्चरन्दं पाहि माम् इति श्रीमन्नारायणीये
अष्टाङ्गयोगवर्णनम् योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ पञ्चमं दशकं विराट् पुरुषोत्पत्तिवर्णनम् व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविगृधौ त्वय्यागतायाल्लयम् नो मृत्युश्च तदामृतं च समभून् नान्हो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथा किल परा नन्दप्रकाशात्मना कालः कर्मगुणाश जीवनिवः विश्वं च कार्यौ विभो सिल्लीलारतिमेयुषी त्वयि तदा निर्लीनता माययुः तेषां नैव वधन्त्य सत्त्वमयि भो शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च पराधकालविगता वीक्षां शिक्षुरुक्षात्मिकां बिभ्राणे त्वयि सुक्षुभे त्रिभुवनि भावाय माया स्वयं मायादः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुः तस्याः सहायक्रियां माया सन्निहितो प्रविष्टवपुषा साक्षी दिग्गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिधात भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् तत्त्वप्रधानस्वयं जीवेऽस्मिन् खलु निर्विकल्पमकमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमक तत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोदिबहुलं विष्णो भवत्प्रेरणात् शोकं च त्रिगुणक्रमात् त्रिविधधा मासात्य वैकारिकः भूयस्तैजसतामसा विधिभवन् नात्येन सत्त्वात्मना देवानिन्द्रियमाणिनो कृतदिशा बाधार्कपाशस्विनः वर्हीन्द्राच्युतमित्रकान् विधुविधि श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यसङ्कृतिमिलत् चित्ताख्यवृद्ध्यन्वितं तच्चान्तःकरणौ विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसधो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रन्नभसो मरुत्पुरपदे सप्तो जनिध्वत्फलात् सप्ताप्योम ततः ससज्जितविभो स्पर्शन्ततो मारुतं तस्मात् रूपमधो महोत च रसं तोयं च गन्धं महीम् एवं माधव पूर्वकलनात् आध्यात्य धर्मान्वितम् उदघ्राममिमं त्वमेव भगवन् आकाश यस्तामसात् एते भूतगणा सदेन्द्रियगणा देवाश्रजादा पृथक् नोषे कुर्भवत् नाण्डनिर्मितिविधौ देवैरग्निभिस्तथा त्वन्नानाविधशुक्तिभिर्नूदगुणः तत्त्वान्यमून्याविशन् चेष्टाशक्तिमुदीर्यथानि घटयन् कैरण्यमण्डव्यधाः अण्डं तत्खलु पूर्वसृष्टसलिले दृष्टः सकस्रं समाः निर्भिन्तन्न गृधा चतुर्दश जगत् रूपौ विराडाह्वयं साहस्रैः करपादमूर्तनिवहै निःशेष जीवात्मकः
निर्बाधोऽसि मरुत्पुरादिवसमां त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट् पुरुषोत्पत्तिवर्णनं पञ्चमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ षष्ठं दशकं विराट्देहस्य जगदात्मवर्णनम्। एवं चतुर्दश जगन्मयदाङ्कदस्य पादालमीश तव पादलौ वदन्ति पादोत्पदेशमभिदेव रसादलन्ते पुल्पद्वयं खलु महातलमद्भुतात्मन् जङ्गे तलादलमदो सुदलं च झानु किञ्चोरुपागयुगलौ वितलादले त्वे शोणीतलञ्जगणमम्रमङ्गनाभिः कक्षस्य शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु हालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरव अन्यैर्निभत्तव भुषे भगवन्नमस्ते त्वद्ब्रह्म तद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्त सन्धांसि केशवगणस्तव केशभाषाः उल्लासि सिल्लियुगलन्द्रिगिणस्य गेकम् पक्ष्यामि पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोष्वियुगलन्तव नासिके द्वे भद्रभे च भगवन् दरोतरोष्टौ तारागणश्च दशनासमनश्च तंष्ट्रा मायाविलासि हसितं स्वशितं समीरः जिह्वासलं वचनमीश शकुन्दभङ्क्तिः सिद्धायदस्वरगणा मुकरन्ध्रमग्निः देवा पूजास्तनयुगं तव धर्मदेवः पृष्टं त्वधर्म इह देव मनःसुधांशः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्षः कुक्षिः समुद्रनिवहावसनं तु सन्ध्ये क्षेब प्रजापतिरसौ कृषणौ च मित्रः श्रोणीस्थलं मृगगणा पदयोर्नकास्ते हस्त्युष्ट्र सैन्दतव मुखागमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्ज बाहुचारूरुयुग्म चरणं करुणाम्बुदे ते संसारचक्रमे चक्र दरक्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाट्यः सरिः समुदयस्तरवश्चरोम धीयादितौ वपुरनिर्वचनीयमेष ईदृक्जगन्मय वपुस्तव कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते पातालयाधिपनमोऽस्तु निरुन्दिरोकान् इति श्रीमद्नारायणीये विराट्देहस्य जगदात्मवर्णनं षष्ठं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव सदुर्दशात्मक जगत् रूपेण जातः पुनः तस्योत्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकम् यो भूस्फीतरजो विकार विकसन् नानासि सृक्षाररसः
सोऽयौ विश्वविसर्गतत्तहृदय सम्पश्यमाण स्वयं बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान् तावत् स्वञ्जगधाम्बते तपतपेत् एवं हि वैकायसी वाणी मे नमशिश्रवः श्रुतिसुखां कुर्वन् स्तभ प्रेरणाम् ओऽसौ मामवदत् पुमानिधि जला पूर्णे जगन्मण्डले दिक्षुत्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यौ वर्षसहस्रमात तपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम् माया यत्र कदाभिनो विकुरुते भादे जगत्यो बहिः शोकक्रोधविमोहसात्त्वसमुखा भावास्तु दूरं गदाः चान्द्रानन्दजरी च यत्र परमज्योतिप्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम च दुर्बुधा हरिमणि श्यामावदातत्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथाविधो न तपता दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमलौ वैकुण्ठरूपं जयेत् नानादिव्यवधूलनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृत्यकात्रलतया विद्योदिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुकात् लक्ष्मी स्वयल्लक्ष्यते यस्मिन् विस्मयनीय दिव्य विभवन् तत्ते पदं देहि मे तत्रैवं प्रतिधर्षिते निजपते रत्नासनात्यासितं भास्वत्कोडिलसत्किरीटकटकात् या कल्पदीप्राकृती श्रीवत्साङ्गितमातकौस्तुभमणिच्छायारुणङ्कारणं विश्वेशां तव रूपमैक्षविधिस्तस्ते विभो पातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वाणमुदारमन्दकसिदस्यन्दप्रसन्नाननम् राजत्कम्बुगधारि पङ्कजधर श्रीमद्भुजामण्डलम् सृष्टुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा सम्प्रमः कमलभूत् त्वत्पादपादोरुहे हर्षावेशव श्रवधो निबदितः प्रीत्या कृधार्दीभवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा पादय द्वैधाद्वैतभवत् स्वरूप परमित् याचष्टतन् त्वां भजे आदाम्रे चरणे विनम्रमदतं हस्तेन हस्ते स्पृशन् भूदस्ते भविधान सर्गविधिभिः बन्धोऽभिसञ्जायते इत्याभाष्य किरन् प्रदोष नितरान् तच्चित्तकूटस्वयं दृष्टौ तं समुधैर्य यः स भगवन् उल्लासयोल्लागताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टमं दशकम् प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते रामे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानान् चोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिदाशरजनेर्बहुशो निनाय
निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमासु पुरतोऽस्य रात्रिम् अस्मातृषां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्रह्मकल्पजनुषां च परायुषां तु सुप्तप्रमोदनसमास्ति तदा विवृष्टिः पञ्चाशदप्तमधुना स्वयवयोर्ध्वरूपम् एकं परार्थमधिवृद्य हि वर्तते सौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिना वरतने स भवद्विलासान् दिनावसानेथ नेथ सरोजयोनिः सुषुप्तिकामस्वयि सन्निलिल्ये जगन्ति सद्भज्जडरं समीयुः तदेदमेकार्णवमास विश्वं तवैव वेशे फणिराजशेषे चलैकशेषे भुवनेश्मशेषे आनन्दसान्द्रानुभवस्वरूपः यको स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत् एत्यादिशताकिलाधौ त्वया प्रसुप्तं परिसुप्तशक्ति व्रजेन तत्राखिल जीवधाम्ना चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिप्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विभुत्य सत्त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेष सूक्ष्मात् मदया निजान्दस्थितेषु विश्वेषु ददाद सृष्टिम् तदस्त्वधीया दयिनाभिरन्धात् उदञ्चिदं किञ्चन दिव्यभस्मं नीलेन निःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानं तदेदतम्बोरुहकुट्मलन्ते कलेपरातोयपदे प्ररूढं बहिर्निरीदं स्फुरद्भिः बहिर्निरीतं परिदस्फुरद्भिः स्वधामभिर्ध्वान्तमलन्यकृन्तत् सम्पुल्यपत्रे नितरां विचित्रे तस्मिन् भवत्वीर्यधृते सरोजे सबत्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्दभूमा ममरोगराशिं निरुन्धिवातालयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्राकारवर्णनं चेति अष्टमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ नवमं दशकं प्रलयवर्णनं जगत्सृष्टिवर्णनं नाम स्थितः स कमलोद्भव तव हि नाभिपङ्गेरुहे उदस्विदिदमम्बुदौ उदिदमिद्यनालोकयन् तदीक्षणकुतूहलात् प्रदिदिशौ विवृत्ताननः चतुर्वदनतामहात् विकसदष्टसृष्ट्यम्बुजाम् मकार्णवविपूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुन्तु नालोकयन् कयेष कमलोदरे महदि निश्चहायो ह्यहम् उदस्विदिदमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवे इति स्म कृतनिश्चयः सकलु नालरन्ध्रात्मना स योगबलविद्यया
समवरूढवान् प्रौढधीः त्वयि मोहनन् न तु कलेबरन् दृष्टवान् ततः स कलनालिका विवरमार्गगो मार्गयन् प्रयस्य शदवस्तरं किमपि नैव सन्दृष्टवान् निवृत्तकमलोदरे सुगनिषण्णये घाकृदीः समाधिबलमादते भवदनुग्रहैकाग्रही शतेन परिवस्तरै दृढसमाधिबन्धोलसत् प्रबोधविशदीकृत सकलभक्तिनी सम्भवः अदृष्टचरमत्कुदन् तव हि रूपमन्दतृषा चष्टपरितुष्टदी उदगभोगभागाश्रयम् किरीटमुकुटोल्लस कटकहारकेयूरयुम् मणिस्फुरतमेकलम् सुपरिवीरपीताम्बरम् कलाय कुसुमप्रभम् कलदलोलकौस्तुभम् वपुस्तदै भावये कमलजन्मने दर्शितम् सुदीप्रकरदर्शित प्रचुर वैभव श्रीपते हरे जय जय प्रभो पदमुपैषितिष्ट्यादृशो पुरुष्वदीयमाशु मे भुवन निर्मितौ कर्मटाम् यदिद्रिहिण वर्णित सगुणपं मा पाहि माम् लभस्व पुनरत्रयी रचन दक्षतामक्षताम् गानमदनुग्रहम् कुरुतपश्च भूयो विदे भवत्व किल साधनी मयि च भक्तिरत्युत्कटेत् सुदीर्य गिरमा दधा मुदितसे ददौ वेदसम् तदङ्कृततभास्तदः स खलु दिव्यसंवत्सरान् अवाप्य च तपोफलम् मतिफलं च पूर्वादिकम् उदीक्ष्य किल कम्पितम् पयसि पङ्कजौ वायुना भवत्फलविजृम्भितः पवनपादसीपीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रगल्प्य भुवनत्रयी प्रवृत्ते प्रजा निर्मितौ तथाविध कृपापरो कुरु मरुत्पुराधीश्वर कमाशु परिपाहि मां गुरुदयोक्तिदैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ दशमं दशकं सृष्टिवैरित्यवर्णनम् वैकुण्ठवर्तितफलोदभवत्प्रसादात् अम्बोजयोनिरसृज किल जीवदेहान् तास्नूनि भूरुकमयानि तदातिरष्टाम् जातिर्मनुष्यनिवहानभिदेव भेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणं विशुद्धै तावत् ससर्ज मनसा जनकं जनन्दं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणी तावत्र कोपमुदितं प्रतिरुन्धदोऽस्य ब्रूमत्यतो जनिभृडो भवतेकदेशः नामानि मे कुरु पदानि च विरिञ्चेत् यादौ हृदोद किल तेन स रुद्रनामा एकादशास्त्यवदया च विभिन्नरूपं रुद्रौ विधाय
तयिता वनिदाश धत्वा तावन्त्यधस्तश्च वधानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तं रुद्राभिरुष्ट्रभयधा कृतिरुद्रसङ्गः सम्पूर्यमाण भुवनत्रयबीजचेताः मामा प्रजा सृजत भश्चरमङ्गलाये याचष्टतं कमलभूत् भवधीरिरात्मा तस्यादसर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरा क्रतुमुनिः पुलकः पुलस्त्यः अङ्गादजायद वसिष्ठतक्षौ श्रीनारदश्च भगवन् भवदङ्कृदासः धर्मादिकान् अभिसृजन् नतकर्तमञ्च वाणीं विधाय विधिरङ्गजसङ्गुलोऽभूत् वद्बोधितैस्तनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणा चतुराननोऽसौ पुत्रेषु देषु विनिधाय ससर्गवृद्धिम् अभ्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य श्रीपुंसभावमभजन्मनुदत्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयं त्वं गोविन्दमारुतपुरेश निरुन्दिरोगान् इति श्रीमन्नारायणीये सृष्टिवैरिध्यवर्णनं नाम दशमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकादशं दशकं जय विजय शापवर्णनं हिरण्यकशिपुः हिरण्याक्षोत्पत्वर्णनं च क्रमेण सर्गे परिवर्तमाने कथाभिदिव्यासनकादयस्ते भवत्पिलोकाय विकुण्डलोकं प्रभेदिरे मारुतमन्दिरेश मनोज्ञैः श्रेयस्सक्काननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वरा प्रापुरतीतकश्याः भवति दृक्षून् भवनं विभुक्षून् ध्वास्तौ जयस्तान् विजयोऽभ्यरुन्धां तेषां च चित्ते पदमागकोभः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानचितप्रचेष्टौ कष्टौ युवां तै जगदिं भजेतम् इति प्रशब्दो भवदाश्रयौ तौ हरिस्मृतिर्नोऽस्ति विधिग्ने मधुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां चार्पितचारुबाहुः आनन्दयं स्थानभिराममूर्त्या प्रसाद्य वीर्भिस्तुवतो मुनीन्द्रान् अनन्यनादावदभाषधौ सम्प्रभ्य योगेन भवैस्त्रिभिर्मा उपेदमिध्यादकृपण्यगादीः स्वधीयभृत्या वदकाश्यपातौ सुरारिवीरा उदितौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य विवान्यौ हिरण्यभूवः कशिभुक्तिलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नादलोकम् रुषाण्यरुन्दां निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रः प्रणाय धावन्ननवाप्तवैरी भवत्प्रियां क्ष्यां सलिले निमज्य सचारगर्वात् विनदन् कदावान् ततो जलेशा सदृशं भवन्तं
यशम्य बभ्रामकवेशयं स्वां भक्तैकदृष्ट्यस्य कृपानिधे त्वं नरुन्दिरोगान् मरुदालयेश इति श्रीमन्नारायणीये जय विजय शाभवर्णनम् हिरण्यगर्भ हिरण्याश्रोद्भवर्णनं चेति एकादशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ द्वादशं दशकं परागवतारवर्णनं भूम्युत्तरणवर्णनं च स्वायम्भुवो मनुरधो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् द्रष्टारमापशरणं भवदङ्घ्रिसेवादुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोजभवकल्पयतत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगौ व्यसिन्तीत् हा हा विभो जलमकन्यबिभं पुरस्तात् अद्याभिमज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणैर्यदोष्य नासा पुडा समभव शिशुघोलरूपी अङ्गुष्टमात्रवपुरुत्पदितः पुरस्तात् भूयोदकुम्भिसदृशः समजृम्भतास्त्वम् अभ्रेतदाविदमुदीक्ष्य भवन्तमुच्चैः विस्मेरधा विधिरघा सह सूनुभिः स्वैः कोसावसिन्त्य महिमा गिरिरुत्थितो मे नासा पुडात् किमु भवेत् तजितस्य माया इत्थं विचिन्त यदिधा दरिशैलमात्रः सत्यो भवन् किल जगर्दिदघोरम् तन्ते निधादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिदास्य मुनयो नुनुवुर्भवन्तम् तस्तोत्रहर्षुलमणा परिणत्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूधरोमा प्रोत्क्षिप्तवालदिरवान्मुखघोरघोनः पूर्णप्रदीर्णजलधः परिपूर्णदक्ष्णा स्तोतृङ्मुनि शिशिरयन्नवतेरितत्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् भ्राम्यद्धिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसादलस्नान् आकम्पयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वा तदैत्यहदकेन रसादलान्ते सौवेशिताञ्जलिति कूडगिडिर्विभो त्वम् आपातु कानविकनय्य सुरारिकेटान् संश्राङ्कुरेण वसुधा मददा सलीलम् अभ्युत्तरन् नटतरां दशनाग्रलग्नमुस्साङ्कुराङ्गिद इवादिकबीवरात्मा उद्धूतघोरसलिला जलधेरुतञ्जन् क्रीडावराहवपुरीश्वर बाहिरोगात् इति श्रीमन्नारायणीये वराहवतारवर्णनं भूम्युत्तरणवर्णनं चेति द्वादशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ त्रयोदशं दशकं हिरण्याक्षवदवर्णनम् हिरण्याक्षं तावत् परत भवदन्वेषणपरं चरन्तं साम्वर्ते वयसि निजसङ्गा परिमिते
भवद्भक्तो गत्वा कपटपडुदे नारदमुनिः शनैरुचे नन्दन् तनुजमभिनिन्दं स्तव फलं समायावि विष्णु हरदि भवति यावसुमति तपो कष्टं किमिदमिति तेनाभिगदितः न तन्क्वासौ क्वासा विधि समुनिना दर्शितपदः भवन्तं सम्प्राप धरणिधरमुद्यन्तमुतकात् अहो आरण्योऽयं बृहयिदि हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तन् दिदिसुदमवज्ञाय भगवन् महीन् दृष्ट्वा दंष्ट्रा शिरसि सहितां स्वेन महसा पयोधावादाय रसभमुदयुङ्क्ता मृदविधौ कदापानौ दैत्ये त्वमभिः गृहीतोन् नदगदः नियुद्धेन क्रीडन् गडगडरवोत्कुष्ठवियता प्रणालो कौसुक्यान् मिलति सुरसङ्गे धृतममुम् नरुन्द्या सन्ध्याद प्रथममिति धात्रा जगदिशे गदोन्मर्ते तस्मिन् तव खलु कथायान्ति दिभुवः गदाघादात् भूमौ झटिति पतिदायामहः भोः मृदुस्मेरास्यस्त्वं तनुजकुलनिर्मूलनचनम् चक्रं कृत्वा करभुवि ददानो रुरुचिषे तदशूलङ्काल प्रतिमरुषि दैत्ये विसृजति त्वयि चिन्दत्येन करकलितचक्रप्रहरणा समारुष्टो मुष्ट्या सकलु विदितं स्वां समदनो कलन्माये माया त्वयि किल जगन्मोहनकरीः ज्योतिष्कणलवनिपादेन विधुते ततो मायाचक्रे विदधगणरोषान्तमनसं करिष्ठाभिर्मुष्टि प्रहृतिभिरभिघ्नन् तमसुरम् स्वभाताङ्कुष्टेन श्रवणपदमूले निरवधिः महाकायः सोऽयन् तव चरणपादप्रतिमतः कलद्रक्तो वक्त्रात् वदतृषिभिश्लाघितहतिः तदा त्वामुत्ताम प्रमदपरविद्योधिहृदयाः मुनीन्द्रासान्द्राभिः स्तुतिभिरनुवन् नत्वरतनुम् त्वचिच्छन्दो रोम चक्षुषिकृतं चतुर्होदारोग्रौ सृगभिवदने चोदरयिटा ग्रहाजिह्वायान्ते परपुरुषकर्णे च समसाः विभो सोमो वीर्यौ वरदकलदे क्षेप्युपसतः मुनीन्द्रैरिध्याति स्तवनमुकरे मोदितमनाः मूर्त्या विमलधरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्त सुकरसविहारी मधुरिभो निरुन्ध्यारोगं मे सकलमभिवादालयपदे इति श्रीमन्नारायणीये हिरण्याक्षवदवर्णनम् नाम त्रयोदशं दशकं समाप्तम् नारायणाखिलकुरो भगवन्नमस्ते नारायणाखिलकुरो भगवन्नमस्ते अथ चतुर्दशं दशकं कपिलोभारूक्यानम् समनुस्मृतावकाङ्क्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्दरमन्दराय हीनं चरितं ते कथयन् सुकन्निनाय समये खलु तत्र
कर्तमाख्यः त्रिहिणच्चाय भवस्तधीयवाचा हृदसर्गरसो निसर्गरम्यं भगवन्स्त्वामयुधं समाशिक्षेवे गरुडोपरि कालमेघगम्रं विलसत्केलिसरोजपाणिपद्मम् हसितोल्लसिदाननौ विभो त्वं वपुराविष्पुरुषेष्मकर्तमाय सुवते पुलकावृताय तस्मै मनुपुत्रीं दयितान्नवाभि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वखदिं चाप्यनुगृह्य निर्गतो भूः समनुष्यदरूपया महिष्या गुणवत्या सुदया च देवहूत्या भवधीरिदनारदोपदिष्टः समगात्कर्तममागधिप्रदीक्षम् मनुनो बहृदाञ्च देवहूतिं तरुणीरत्नमवाप्य कर्तमोऽसौ भवदर्शननिवृतोऽपि तस्यां दृढशुश्रूषणया ददौ प्रसादम् सबुणस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरत्येव बुधेषु देवहूत्या शतवर्षमधव्यधीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता सुखो न्यवासीत् निजभर्तृगिरा भवन्निषेवा निरधाया मददेव देवहूत्यां कपिलस्वमजायदा जनानां प्रदयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्तमे प्रसन्ने मदसर्वस्वमुपादिशञ्जनन्यै कपिलात्मक वायुमन्दिरेश त्वरितं त्वं परिपाहि मां कदौकात् इति श्रीमन्नारायणीये कपिलोपारुख्यानं नाम चतुर्दशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ पञ्चदशं दशकं कपिलोपदेशवर्णनम्। मदिरिह गुणसक्ता कन्तकृत्येष्वसक्ता स्वमृतकृतपरुन्दे भक्तिभक्त्योगस्तु शक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलदनुरुदित्वं देवहूत्यै नगादीः प्रकृतिमहदहङ्गा राष्ट्रमाद्राष्ट्रभूतान् यभिहृदतभिदसाक्षी पुरुष पञ्चविंशः इति विदितविभागो उच्यतेऽसौ प्रकृत्याः कपिलतनुरुदित्वं देवहूत्यै न्यगादीः प्रकृतिगतगुणौकैः नाज्यते पुरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वा लोचनैः साभ्यपेयात् कपिलतनुरुदित्वं देवहूत्यै नगादीः विमलमधिरुभात्यैः आसनाद्यैर्मदङ्गं गरुडसमधिरूढन् दिव्यभूषायुधाङ्गम् उचितुलितमालं शीलयेतानुवेलं कपिलतनुरुदित्वं देवहूत्यै नगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मैसूरसरिदोह चित्तानुवृद्धिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरुदित्वं
देवहूत्यै न गाति अहह बहुल हिंसा सञ्जिधार्तै कुटुम्बं प्रतिदिनमनुष्पुष्णन् स्त्रीजिदोपबाललाली कृषदिः गृहः सक्तो यादनामय्य भक्तः कपिलतनुरुदित्वं देवहूत्यै न गाति युवति जडर किन्नो जातबोधोऽप्यकाण्डे प्रसवकलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरभिपदमुख्य एव तारुण्यकाले कपिलतनुरुदित्वं देवहूत्यै न गाति पितृसुरगणयाजी कार्मिको यो गृहस्थः स च निपतति काले दक्षिणात्वोपकामी मयि निहितमकामं कर्मदूदः पदार्थं कपिलतनुरुदित्वं देवहूत्यै न गाति इति सुविदवेद्यान् देवहे देवहूतिं हृदनुदिमनुगृह्य त्वङ्गदो योगिसङ्गैः विमलमदिरधासौ भक्तियोगेन मुक्ता त्वमभिजनहितार्थं वर्तते प्राहुतीच्यां परम किमु भूत्या त्वत्पदाम्बोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विदून् यामयान्मे कुरु भवनपुरेश त्वय्युपादस्त्वभक्तिम् यदि श्रीमन्नारायणीये कपिलोपदेशवर्णनं पञ्चदशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अत षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च दक्षो विरिञ्जतनयोदमनोस्त्वनूजां लब्ध्वा प्रसूदिमिक षोडश चापकन्याः धर्मे त्रयोदश दधौ विदृशु स्वधाञ्च स्वाहां कविर्भुजि सदीङ्गिरिषे त्वदंशे मूर्तिर्हि धर्मगृहिणीषु तुवे भवन्तं नारायणं नरसकं महितानुभावम् यज्जन्मनि प्रमुदिता कृततूर्यघोषाः पुष्पोत्करान् प्रभवृषुर्नुवुस्सुरौगाः दैत्यं सकस्रकवचं कवचैपरीतं सागस्त्रवत्सरतपः समराभिलव्यैः पर्याय निर्मिततपः समरौ भवन्तौ शिष्टैककङ्कणमुन्यकतां सलीलम् अन्वाचरन्नुपदिशन्नभिमोक्षधर्मं त्वं भ्रातृमान् पतरिकाश्रममध्यवासीः शक्रोदते शमतभो बलनिस्यहात्मा दिव्याङ्गना परिवृतं प्रजिगायमारम् कामो वसन्तमलया नीलबन्धुशाली कान्ताकटाक्षविशिगैर्विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्बमुदीक्ष्य च त्वां वेदस्त्वयाद जगते मृदुहासपाजा भीत्या गजवसन्तसुराङ्गनावः मन्मानसन् विहजुषुत्वमिति ब्रुवाणः त्वं विस्मयेन परिदस्तु वदामदैष्यां राधश्चयस्व परिचारककादराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वत्तासिका परिमलै किल मोहमापुः तत्तान् त्वया च जगृहुस्त्रभयैव सर्वासि गर्वशमनीं गुणरुर्वशीं ताम् दृष्ट्वोर्वशीं तव कदाञ्च निशम्य चक्रः
पर्याकुलो जनिभवन् महिमावमर्षात् एवं प्रशान्तरमणीयतरावदारात् त्वत्तोऽधिको वरद कृष्णधनुस्त्वमेव दक्षस्तु धातुरधिलालनयाजोन्दः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धस भवत् ननु मेव शर्वं यज्ञे च वैरभिषुणे स्वसुधाव्यमानीत् कृद्देशमर्तिदमहः सदुकृत्तशीर्षः देवप्रसादिदहरादलप्तजीवः त्वत्पूरिदक्रदुवर पुनरापशान्तिं सत्त्वं प्रशान्तिकरबाह्यमरुत्पुरेश इति षोडश नरनारायणावदवर्णनं लक्षयाकवर्णनं चेति षोडशं दशकं समाप्तं नारायणाखिल कुरो भगवन्नमस्ते नारायणाखिल कुरो भगवन्नमस्ते अथ सप्तदशं दशकं ध्रुवचरितवर्णनं नाम उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचेर्नितरामभीष्टा अन्या सुनीधिरिति भर्दुरनादृदासा त्वामेव नित्यमकदिशरणं गताभूत् अङ्गेऽपि दुःसुरुचिपुत्रगमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीदिषु दिशुदोदिरोक्ष्यन् आशिक्षिभे किल शिशुः सुधरां सुरुच्या दुःसन्ध्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति धारवश्ये दूरं दुरुक्तिनिगतः सकतो निजाम्बां सा विश्वकर्मगति सन्दरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्यतोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्ट नारद निवेदित मन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्णा हृदये नगरीं गतेन श्रीनारदेन परिचान्वित सिद्धवृद्धौ बालस्तदर्पितमनाक्रमवर्तितेन निन्ने कठोर तपसा किल पञ्चमासात् तावत्तपो बलनिरुत्वसिसे दिगन्ते देवार्तिदस्तमुदयत् करुणार्थचेताः त्वत्रूपचित्रसनिलीनमदे पुरस्तात् आविर्बभूविद विभो गरुडाधिरूढः त्वद्दर्शन प्रमद भारतरङ्गिदन्तं दृग्भ्यां निमग्नमिव रूप रसायनेते दुष्टूषमाणमवगम्य कपोलदेशे सम्पृष्टवानसिधरे न दधाधरेण दावत् विबोध विमलं प्रणुवन्दमेनम् आपाशदास्तमवकम्य ददीयभावम् राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् इत्यूतुषित्वैकदे नृपनन्दनोऽसौ आनन्दिदा किल जनो नगरीमुपेतः प्रेमे चिरं भवदनुग्रहपूर्णकामः ताते गदे च वनमादृतराज्यभारः यक्षेण देवनिगते पुनरुत्तमेऽस्मिन् यक्षैस्य युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्नहृदयात् धनतादुपेतात् त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्धे भवत्पुरुषनीतविमानयातः मात्रा समं ध्रुवपदे मुदितोऽयमास्ते एवं सवृच्छनबालनलोलतीस्त्वं वाधालयादिबनिरुन्दिममामयौकान् इति श्रीमन्नारायणीये
ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तम्। नारायणाखिल कुरो भगवन्नमस्ते। नारायणाखिल कुरो भगवन्नमस्ते। अथ अथ अष्टादशं दशकं मृदुचरितवर्णनम्। जातस्य ध्रुवकुल एव शृङ्गकीर्तः अङ्गस्य व्यजननि सुदस्य वेन नामा। तद्दोषव्यदितमदिः स राजवर्यः त्वत्पादे विहितमनावनं गतोऽभूत्। पापो भीक्षिशितलपालनाय वेनः पौत्रात्यैरुपनिहितकठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्यरौसीत्। सम्प्राप्ते हितकथनाय तापसौखे मत्तोऽन्यो भुवनपतिर्न कश्चनेति। त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शाभाग्नौ शलपदशामनायिवेनः तन्नाशात् कलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे। त्यक्ता के परिमदिता तदोरुदण्डात् उदण्डे परिमदिते त्वमाविरासीः। विख्यातपृदुरुदितापसो तापसोपदिष्टैः सुधात्यै परिणुतभा विभूरिवीर्यः वेनार्त्या कबलितसम्पदं दरिद्रीम् आग्रान्तं निजधनुषा समामकाशीः। भूयस्तां निजकुलमुख्यवस्य युक्तैः देवात्यैः समुचितचारुभाजनेषु अन्यादीन्यभिलक्षितानि यानि तानि स्वच्छन्तं सुरभिधनु मधुदुहस्त्वम्। आत्मानै यजति मगैस्त्वयि त्रिधामन् आरक्ते शततमवाजिमेदयागे स्वत्तालुशतमगयेत्य नीचवेषः कृत्वाश्वं तव तनयात् पराजितोऽभूत्। देवेन्द्रं मुहुर्दिवाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे कृतोः साक्षात् त्वं मधुरिमपुमै क्षता स्वयं स्वम्। तत्तौ वरमुपलभ्य भक्तिमेकां गङ्गां देविहितपद कदापि देव सत्रस्तं मुनिनिवहं हितानि संशन् ऐक्षिष्टाः सनकमुखान् मुनीन् पुरस्तात्। विज्ञानं सनकमुखोदिदन्तधानः स्वात्मानं स्वयमगमुनान्दसेवी। तत्तातृभृदवपुरीशश्चत्वरं मे रोगौकं प्रशममयवा तगेहवासिन्। इति श्रीमन्नारायणीये मृदुचरितवर्णनं नाम अष्टादशं दशकं समाप्तम्। नारायणाखिल कुरो भगवन्नमस्ते। नारायणाखिल कुरो भगवन्नमस्ते। अथ एकोनविंशतितमं दशकं प्राचेदशकथानुवर्णनम्। वृत्तोऽस्तु नप्ता पृथुधर्मकर्मटः प्राचीनबर्हिर्युवदौषधकृतौ प्रच्छेदसो नाम सुदेशसश्रुतान् अजीजनत्वद्करुणाङ्कुरानिव विदुःशुश्रूषा निरतस्य शासनात् भवत्तपस्या विरतात् दशाभिते पयोनिधिं पश्चिममेत्य तत्तडे सरोवरं सन्ददृशुर्मनोहरम्। तदा भवतीर्थमिदं समागतः भवो भवस्येव गदर्शनाकृतः प्रकाशमासाद्य पुरप्रसेदसाम्
तमस्तवस्त्वं स्तव स्तवञ्जबन्धस्ममी जलान्तरे पवन्दमासे विशतायुतं समाः भवः सुगास्वादरदा रसादमीश्वियान् बभूव कालो ध्रुववर्णशीघ्रता तपोभिरेषा मदिमार्तवर्दिभिः स यज्ञहिंसा निरतोऽपि भावितः पिताभिदेशां गृहयादनारद प्रदर्शिदात्मा भवदात्म इताययौ कृपाबलेनैव पुरप्रचेदसां प्रकाशमागापदकेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्जितत्युदिः प्रचेदसां तावदया च तामभित्वमेव कारुण्यपरोत्वरानताः भवद्विचिन्त्याभिशिवाय देहिनां भवत्वसौ रुद्रनु नुदिश्च कामदा अवाप्य कान्तान् दनयामहीरुहां तया रमध्वन् दशलक्षवस्तरे सुतोऽस्तु दक्षो ननु दर्शनाश्च मां प्रयास्यदेदिन्यदैवतान् तदक्षते भूदलरोदिनस्तरून् कृधादकन्दो द्रुहिणेन वारिताः क्रमैश्च दत्तान् तदुक्तकालं शुकिनोभिरेमिरे अवाप्य दक्षं च सुतं कृधात्वराः प्रचेदसो नानरदलब्धया धिया अवापुरानन्दपदं तदा विदः त्वमीशवादालयनाद पाहि माम् इति श्रीमन्नारायणीये प्राचेदसकथावर्णनम् एकोनविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ विंशतितमं दशकं ऋषभयोगीश्वरचरितवर्णनम् प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेत्रराजानुदितो हि नाभिः त्वां दृष्ट्वा निष्टतमिष्टिमध्ये तवैव दुष्टै कृतयज्ञकर्मा अभिष्टुतस्तरमुनीश्वरैस्त्वं राज्ञस्त्वतुल्यं सुतमध्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधाभर्हिषि विश्वमूर्ते नाभिप्रियाया मदमेरुदेव्यां त्वमंशधो भूरुषभाभिधानः अलोकसामान्यगुणप्रभाविदाशेषजनप्रमोदः त्वयि त्रिलोकी पृथिराज्यभारं निधाय नाभिः सगमेरुदेव्या तपोवनं प्राप्य भवन्निषेवि गतः किलानन्दपदं पदन्ते इन्द्रस्त्वदुःखर्ष कृदादमर्षात् पवर्षणास्मिन् न जनाभवर्षे यथा तदा त्वन्निजयोगशक्त्या स्ववर्षमेनन् व्यददासु वर्षम् चिदेन्द्रदत्तां कमनीं जयन्तीम् अधोद्वहन्नात्मरदाशयोऽपि अजीजनस्तत्र शतन्तनूजान् येषां क्षितीशो वरधोग्रजन्मा न वा भवन् योगिवरा नवान्ये स्वभालयन् भारतवर्षखण्डान् सैकात्वशीतिस्तव शेषपुत्राः तपोबलाद् भूसुरभूयमीयुः उक्त्वा सुदेभ्योदमुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमकंस्य वृद्धिम् आदाजडोन्मत्तपिशाचर्याम् परात्मभूतोऽपि परोपतेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृष्णां महीमहीनात्मरसाभिलीनः
शयुव्रधौ सयुव्रदङ्को मृगकाकचर्यां चिरञ्चरन्नाभ्यपरं स्वरूपं तवाहृदाङ्गः कुडकाचले त्वं तापान् ममापाकुर्वादनाथ इति श्रीमन्नारायणीये विंशति ऋषभयोगीश्वरचरितवर्णनम् विंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकविंशतितमं दशकम् जम्बूद्वीपादिषु भगवद् उपासना प्रकारवर्णनम् मध्योद्भवे पुवैलावृतनाम्नि वर्षे गौरी प्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुदिभिः समुपास्यमानम् सङ्घर्षणात्मकमधीश्वर संश्रये त्वाम् पत्राश्वनामगैलावृतपूर्ववर्षे पत्रश्रवोभिर्ऋषिभिः परिणूयमानम् कल्पान्तकूटनिगमोद्धरणप्रवीणम् ध्यायामि देवकयशीर्कदनुं भवन्तम् ध्यायामि दक्षिणकदे हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् उत्तुङ्गशान्तधवलाकृतिमेघ शुद्ध ज्ञानप्रदं नरहरिं भगवन् भवन्तम् वर्षे प्रसीदि ललितात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुधैश्च निषेव्यमानम् प्रियाय धृतकामदनुं भजे त्वाम् रम्येऽप्युदीसि खलु रम्यकनाम्नि वर्षे तत्वर्षणादमनुवर्य सपर्यमाणम् भक्तैकवत्सलममस्सरकृत्सुपान्तम् मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षेऽहं हिरण्यमखसमाह्वयमौद्रराहम् आसीनमध्रिधृतिकर्मडकामटाङ्कम् संसेवदेवि तृगणप्रवरोर्यमायम् तन्त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रिययादरण्या संसेविदो महितमन्त्रनुदिप्रभेदैः दंश्राग्रकृष्टगणपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विघ्ननुदयज्ञवराहमूर्ते याम्नां दिशं भजति किं पुरुषाख्यवर्षे संसेविदो हनुमता भाजा सीधाभिराम परमाद्भुतरूपशाली रामात्मक परिलसन् परिभाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुदिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसः परिभाहि भूमन् लाक्षेर्गरूपमयि शाल्मल इन्दुरूपं दीपे भजन्ति कुशना मणिवह्निरूपं क्रौञ्चेम्बुरूपमदवायुमयं च शाके तां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडुः प्रकरैश्च उच्चादिकेष्ववयवेष्वविकल्प्यमानैः त्वं शिशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्दिन नरकं मम सिन्धुशायिन् पादालमूलभुविषेदधनुं भवन्तम्
लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृदहलं भुजाङ्गनाभिः दुष्टं हरगतान् गुरुतेन नाथ इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनं चेति एकविंशतितमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ द्वाविंशतितमं दशकम् अजामिलोपाख्यानम्। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपदान् गृहाश्रमे गुरो गिराकाननमेद्य दृष्टवान् सुदृष्टशीलां कुटलां कुलटां मदाकुलां स्वतः प्रशान्तोऽपि तदा हृदाशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमो भवन् पुनः तथो भवन्नामयुते सुते रतिं संमृत्युकाले यमराज किङ्करान् भयङ्करां स्त्रीनभिलक्षयन् धिया पुरामणात्वत् स्मृतिवासनापलात् जुहावनारायण नामकं सुतम् दुराश्रयस्यापि तदात्मनिर्धदत्वदीयनामाक्षरमात्रवैभवात् पुरोभिभेदुर्भवदीयपार्षदा सदुर्भुजापीतपटा मनोरमाः अमुञ्च सम्भाष्य विकर्षतो पठान् विमुञ्च सेत्यारुदुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापं निखिलन्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृते विभो दण्डनमस्ति पण्डिताः न निष्कृतिर्विदिता भवातृषाम् इति प्रभो त्वत्पुरुषापभाषिरे श्रुतिस्मृतिभ्या विहिता वृधातयः पुनन्ति पावन्नलुनन्ति वासनाम् अनन्दसेवादु निगृह्णन्ति त्वयि इति प्रभो त्वत्पुरुषापभाषिरे अनेन भो जन्म सहस्रकोटिभिः कृतेषु पापेष्वभिनिष्कृतिः कृता यदगृहीन्नाम भयो कुलो हरे इति प्रभो त्वत्पुरुषापभाषिरे नृणाम बुद्ध्याभिमुकुन्द कीर्तनं तकस्य कौघान् महिमास्य दादृशः यदात्निरेधांसि यदौषधं कदाः इति प्रभो त्वत्पुरुषापभाषिरे इति हृदैराम्य पडैरपाश्रुते भवत्पडानां च गणेति रोहिते भवस्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवत्पडैरसौ स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रि भक्तेषु न गम्यतामिति स्वकीयभृद्ध्या तुच्चकैः सदैव वाधालय नाद पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानम् द्वाविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ त्रयोविंशतितमं दशकं दक्षसरितं चित्रकेतुव्यानम च प्राचेदसस्तु भगवन्नपरो हि दक्षः त्वस्सेवनौ व्यथितसर्गविवृद्धिकामः आविर्बभूवि तदा लसतष्टबाहुः तस्मै वरं ददिदतां च वधूमसिक्मीम् तस्यात्मजास्त्वयुधमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मागमापुः नैकत्र वासमृषये समुपोच शापम्
भक्तोत्तमस्पृ भक्तोत्तमस्पृशि रणुग्रहमेव मेने षष्ट्या तदो दुहितृभिः सृजदः कुलौघान् तौहितृनुरततस्य स विश्वरूपः त्वस्तोत्रवर्मिदमजाभयदिन्द्रमाचौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्सूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्धैगपुत्रमद तत्र हते सपत्नी सङ्गैरमुह्यदवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य दावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्शनविदौ नृपतिन्ययुङ्क्तः सोऽस्त्रं च मन्त्रमभि नारदोदलब्ध्वा तोषाय शेषवभुषो ननु ते तपस्यन् विद्याधरोऽधिपतितां सहि सप्तरात्रे लब्ध्वाप्यकुण्ड मदिरन् बभजद्भवन्तं तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुदिसिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुदिभिः प्रसन्नः तत्त्वमनुगृह्य तिरोदधात् त्वद्भक्तमौलिरधसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं सङ्गाभयन् गुणगणं तव सुन्दरीभिः सङ्गादिरेकरहितो ललितं चचार अद्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरूभ्य गिरिमाभ्यमहः समाजे निःशङ्गमङ्गकृतवल्लभमङ्गजारिं तं शङ्करं परिगसन् मयाभिषेपे निःसम्भ्रमस्त्वयमयाचितशापमोक्षः वृद्ध्रा सुरध्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मधत्वकदनैः समरे विचित्रं शत्रोऽपि विभ्रममभास्य गदः पदन्ते त्वस्सेवनेन दिदिरेन्द्रवदोत्यधापि दान् प्रत्युदेन्द्रः सुहृदो मरुतोऽपि लेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तद्दादृशस्त्वमवमां पवनालयेश इति श्रीमन्नारायणीये त्रयो दक्षसरितं चित्रकेतुभ्या नमः चेत् दक्षसरितं चित्रकेतुभ्या नमः चेति त्रयोविंशतितमं दशकं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते।